नमस्ते वार्ता संस्कृतं प्रति स्वागतम् ईमत्र दुर्गा आदौ प्रमुखाः वार्ताः। News headlines brought to you by KMCT Group of Institutions. प्रिय छायाग्राहकाय श्रद्धाञ्जलि जलं दृश्यवाहिन्याः तिरुवनन्तपुरं जनपदस्थ छायाग्राहकः अभिजित् श्रीकुमार वाहनापघाते मृतः 26 वर्षीयः आसीत्। जनं परिवारस्य सादर प्रणामः। ദേശീയ പരീക്ഷാ ഭേദഗതി ബീജകം ലോക്സഭായാം പരിപത്രേ ചോരണായ 10 വർഷാണി കാരാगारवासं 10 കോടി रूप्यकाणि दण्डनं च प्रतिपक्षकोलाहलेन सभा स्थगिता अभवत्। अधिवेय निवाससौधे CJP कलापकारिणां लहरी समारोहः आघोषणं धर्मेन्द्रप्रधानस्य स्थानत्यागात् परं परदूषणी दलाद अभिजित् दीपके सौरभ दास आशुतोष रङ्गः च उमर खालिदस्य विमोचनाय प्रवर्तकोषणाय द्वौ निबद्धौ। ഗുരുവായൂർ ദേവസ്വം സമിത്യः ആർത്ഥികവ്യവഹാരേഷു ഗുരുതരവ്യതിക്രമः നിരീക്ഷണം അഭിലേഖപരീക്ഷായാं സാങ്കേതിക ആർത്ഥികव्यवहाराणि दोषरहितं नास्ति इति उच्चन्यायालयः अभिलेखपरीक्षाक्षेत्रस्य उपनिदेशकः च श्वः न्यायालये उपस्थितः भूयादिति निर्देशः। वार्ताः विस्तरेण। ഇറാൻ US ശാശ്വത ശാന്തി പാലന ചർച്ചയെ സാധ്യതാः പശ്ചിമേഷ്യ സംഘർഷം സമാപനായ ഒമാൻ ഖത്തർ രാഷ്ട്രയോः വിദേശകാര്യമന്ത്രിണौ दूरवाणी द्वारा चर्चाम् अकुरुतां सैनिकप्रक्रमं समाप्य शान्तिचर्चायै साहचर्यं विदत्तमिति अमेरिकायाः UN अम्बासिडर् मैक् वाट्स् अवोचत्। 13 दिनानाम् आक्रमणात् परं दिनत्रयात् अमेरिका इरानं विरुध्य सैनिकप्रक्रमं स्थगितम् इति इरान् अपि अवोचत्। ओमान् विदेशकार्यमन्त्री खत्तर् विदेशकार्यमन्त्री च दूरवाणीद्वारा सम्भाषणम् अकरोत्। इरान् विरुध्य सैनिकप्रक्रमः तात्कालिकदृष्ट्या समापितम् इत्येतत् समाधानसम्भाषणाय साहचर्यम् आनयति इति अमेरिकायाः UN अम्बासिडर् मैक् वाट्स् अवोचत्। Some talks, some space. Talks are ongoing. They're happening at every level, from the more technical aspect of it all the way to the highest levels, of course, within both the Iranian government and the U.S. government. What we are constantly seeing, though, is on the Iranian regime side, they are divided. There is internal fighting. Some are seeking the guidance of the supreme leader. Others want to move into a different direction. US इरान् चर्चा पुनरारम्भं कर्तुं समाधानव्यवस्थां प्रावर्तिकं कर्तुं च प्रक्रमः आवश्यकः इति खत्तर् विदेशकार्यमन्त्रालयम् औद्योगिकतया व्यक्तम् अकरोत्। होर्मुस् समुद्रात् स्वतन्त्रतया महानौकानां गतागतं कर्तुं प्रक्रमः अनिवार्यमिति खत्तर् विदेशकार्यमन्त्रालयम् अवदत्। वार्तादलं जनम्। CJP कलाकारिणः अधिवेय निवाससौधे लहरी समारोहे भागम् अगृह्णन् दृश्यानि प्रकाशितानि सन्ति। पूर्वतन शिक्षामन्त्री परिवारस्य धर्मेन्द्रप्रधानस्य स्थानपरित्यागात् परम् अस्ति। समारोहः संघाटयता 5 नक्षत्रसौधे लक्षशः रूप्यकाणां व्ययं प्रवृत्तमिति वृत्तान्तः सूचयन्ति। अभिजित् दीपके सौरभ दास आशुतोष रङ्गः च दृश्येषु सन्ति। ദേശീയ പരീക്ഷാ ഭേദഗതി ബീജകം കേന്ദ്രമന്ത്രി ജിതേന്ദ്ര സിംഗ് ലോക്സഭായാം അവതരത്। प्रश्नपत्रचोरणाय कारागारवासदण्डः 10 वर्षं यावत् वर्धनाय तथा 10 कोടി रूप्यकाणि दण्डनविधानाय च बीजेके व्यवस्थां विदधाति। प्रतिपक्ष प्रतिषेधे हेतुना लोकसभा 5 वादनपर्यन्तं स्थगिता जाता। 6 होरापर्यन्तं चर्चायै सिद्धाः भवन्ति इति महावदः सभां बोधयत्। बिहार राज्ये परीक्षा विवाद छायायाम् अक्रमं कृते अभियोगे पूर्वतनमन्त्री लालू प्रसाद यादवस्य पुत्रः तथा जनशक्ति जनतादल अध्यक्षः तेज प्रताप यादव निबद्धो जातः।
पाट्ना गान्धी प्राङ्गणे रक्षकगणं प्रति शिलैवक्षेपं तदा रक्षकयानानां नाशनं कृताय घटनायामस्ति प्रक्रमः वदयन्तानि प्रतिभाव्यराहिता नियमप्रक्रमः च आयोजेत तेजप्रतापं 14 दिनानि यावत् आसीदं प्रेक्षयेत न्यायालयः नीट उद्योगार्थिनां प्रतिषेधस्य नाम्नि बिहार राज्ये प्रतिपक्षेण आयोजित निर्बन्धितावकाशः पाट्नायां विध्वंसकक्रमाणि समाचरन् गान्धी प्राङ्गणे परिसरे सम्मिलिताः प्रतिषेधकाराः रक्षकगणोपरि आक्रमणम् अकुर्वन् अक्रमेभ्यः नेतृत्वं प्रदत्तं लालू प्रसाद यादवस्य पुत्रं भूतपूर्वमन्त्रिप्रवरं तेज प्रताप यादवं बिहार रक्षकाः निबध्नाता सुरक्षादायित्वं निरवहन् रक्षकाणाम् आक्रमणं रक्षकायानं नाशयत रक्षकालयाधिकारिणां परीक्षतः अकारयन् इत्यादि गुरुतरदोषाः तेजप्रतापोपरि आरोपयत भारतीयन्यायसंहितायाः 99 अनुच्छेदप्रकारं वधयज्ञानि प्रतिभाव्यरहित नियमाः आयोजिताः सन्ति शनिवारे सायंकाले सेण्ट्रल पाट्नायाः वाणिज्यकेन्द्रात् निबद्धं तेजप्रतापम् अर्धरात्रौ जुडिशियल् मजिस्ट्रेट् सविधे उपस्थापयत परं 14 दिनेभ्यः आसीदं कल्पयत न्यायालयः पादकीं पाट्नायाः बेयूर सेण्ट्रल कारागारं प्रेक्षयेत प्रतिषेधानां नाम्नि शान्तिध्वंसनाय प्रयत्नं कुर्वन् दूषकान् प्रति नियमप्रक्रमः स्वीकृतमस्ति बिहार प्रशासनकाराणां निर्णयः वार्तादलं जनम् जम्मूकश्मीरे भक्तिमुखरित अन्तरीक्षे अमरनाथ यात्रां प्रारब्धः भक्तानां 20तमसङ्घः सायुधसेनायाः संरक्षणे जम्मू भगवती नगर स्थानात् तीर्थाटकानां यानां कश्मीर गुहामन्दिरं प्रति प्रवेशयेत बाबा बर्भिनः दर्शनाय राष्ट्रस्य विविधस्थानात् सहस्रशः तीर्थाटकाः यात्रां करोति केन्द्रसर्वकारस्य सायुधसेनायाः संरक्षणे सुरक्षां विधाति अमरनाथ तीर्थाटने बाबा बर्फानिनः आशीर्वादं सम्प्रार्थ्य अमरनाथ यात्रायाः 20तमसङ्घः जम्मूतः यात्रां प्रारब्धः प्रातःकाले भवति नगरयात्री निवासात् सायुधसेनायाः संरक्षणे तीर्थाटकानां यानं काश्मीरे प्रवेशयेत बालमहलादीनां वरिष्ठानां च भक्तजनसङ्घं हर हर महादेव ध्वनिमुखरिते वातावरणे सञ्चरति तीर्थाटकानां सुरक्षाविधानाय मोदी सर्वकारः जम्मूकश्मीर प्रशासकाः च पूर्वसिद्धताः अकुर्वन् जम्मू श्रीनगर देशीयमार्गे CRPF प्रदन्य काश्मीर रक्षकगणानां विन्यासः अकरोत् हाईटेक् कण्ट्रोल् कोष्ठाः छायाग्रहण्यः साटेलैट् ट्रक्किंग् सुविधाः च उपयुज्य सर्वदा निरीक्षणं कुर्वन्ति प्रतिकूलवातावरणं कठिनतर गिरिशृङ्गानाम् आरोहणं च कृत्वा लक्षशः भक्ताः बाबा बर्फानिं दर्शयेत यात्रामध्ये भक्तेभ्यः वैद्यसहायप्रदानाय शिबिराणि विश्रमकेन्द्राणि अन्नदानमण्डपाः च सज्जीकृतानि सन्ति भारतस्य देशीय ऐक्यं भक्तिं च प्रतिनिधानं कुर्वन् अमरनाथयात्रां सुरक्षितं कर्तुं सर्वविधसुविधानां प्रकल्पनाय भवत्यत्र वार्तादलं जनम् वार्तासंस्कृतम् अत्र सम्बन्धिते अग्रिमवार्तासंस्कृतं श्वः सायं पादोन 5 अधिकवार्तानां दृश्यानां कृते जनन् TV.com सन्दर्श्यतां शुभं भूयात्।